प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11:15 दृश्यश्रव्यसंवादतन्त्रेण भारतीय रिजर्व बैंकस्य द्वयोः नूतनयोः उपभोक्तृकेन्द्रितपदक्रमयोः शुभारम्भं करिष्यति। एतौ पदक्रमौ स्तः भारतीय रिजर्व बैंकस्य प्रकीर्णप्रत्यक्षयोजना, एकीकृतलोकपालयोजना च। तमिलनाडौ अतिवृष्टिम् अभिलक्ष्य एका सुखदा वार्ता। भारतीय ऋतुविभागेन सूचितं यत् अद्य सायंकालं यावत् एतत् वायोः आपीडः पश्चिमोत्तरदिशि गत्वा क्षीणः भविष्यति। जम्मूकश्मीरे सुरक्षाबलैः एका महत्वपूर्णा उपलब्धिः प्राप्ता। श्रीनगरस्य बेमिनायां जाते संघर्षे सुरक्षाबलैः एकः आतङ्कवादी मारितः। पूर्वमेव कुलगाम जनपदे अपि सुरक्षाबलैः एकः आतङ्कवादी मारितः आसीत्। सीमावर्ती क्षेत्रेषु चीनस्य निर्माणकार्यसम्बद्ध पेण्टागन इत्यस्य विवरणम् अभिलक्ष्य भारतस्य प्रतिक्रिया। विदेशमन्त्रालयस्य प्रवक्ता अरिन्दमः बागची उक्तवान् यत् भारतेन अस्माकं क्षेत्रेषु चीनस्य एतादृशाः अवैधाः अधिकाराः, अनुचिताः घोषणाः न कदापि स्वीकृताः। अपि च क्रीडावार्तासु ऑस्ट्रेलिया 20-20 क्षेपचक्रीयायाः ICC विश्वचषकीय क्रिकेट स्पर्धा श्रृंखलायाः निर्णायकचक्रं प्राविशत्। गुरुवासरे आयोजिते प्रतियोगितायाः द्वितीये उपान्त्यचक्रीये द्वन्द्वे ऑस्ट्रेलिया देशेन पाकिस्तानं 5 क्रीडकैः पराजितम्। अपि च अद्य लोकसेवा प्रसारण दिवसः अस्ति। ध्यानास्पदम् अस्ति यत् महात्मा गान्धी एकवारम् एव 47-अधिक-1900 वर्षे नवेम्बर् मासस्य 12 दिनाङ्के दिल्ल्याः आकाशवाणीम् आगतः। तदा आरभ्य प्रतिवर्षम् एतद्दिनं लोकसेवा प्रसारण दिवसरूपेण आमान्यते। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेंद्र मोदी अद्य प्रातः 11:15 दृश्यश्रव्यसंवादतन्त्रेण भारतीय रिजर्व बैंकस्य द्वयोः नूतनयोः उपभोक्तृकेन्द्रितपदक्रमयोः शुभारम्भं करिष्यति। एतौ पदक्रमौ स्तः भारतीय रिजर्व बैंकस्य प्रकीर्णप्रत्यक्षयोजना, एकीकृतलोकपालयोजना च। शासकीय प्रतिभूत्यापणे प्रकीर्णनिवेशकानां वृद्धिः प्रकीर्णप्रत्यक्षयोजनायाः उद्देश्यम् अस्ति। एतेन पदक्रमेण एतादृशाः निवेशकाः भारतसर्वकारेण राज्यसर्वकारैः च प्रसारितासु प्रतिभूतिषु साक्षान्निवेशं कर्तुं शक्ष्यन्ति। निवेशकाः भारतीय रिजर्व बैंक माध्यमेन अन्तर्जालीयाः शासकीय प्रतिभूतिलेखाः सरलतया उद्घाटयितुं शक्ष्यन्ति। एषा सेवा निःशुल्कं भविष्यति। पुनः अपरः पदक्रमः अस्ति भारतीय रिजर्व बैंकस्य एकीकृतलोकपालयोजना। एतस्य उद्देश्यम् अस्ति परिदेवनानां दूरीकरणाय वर्तमानप्रणाल्यां भूयः अपि परिष्कारः। एतेन संस्थाः विरुध्य ग्राहकाणां परिदेवनाः दूरीकर्तुं भारतीय रिजर्व बैंकं नियमान् निर्मातुं शक्ष्यति। एतस्याः योजनायाः केन्द्रीयं विषयवस्तु एकं राष्ट्रम् एकः लोकपालः इत्येतस्याम् अवधारणायाम् आधृतम् अस्ति। एतद् अन्तर्गतम् एकम् अन्तर्जालपटलम्, एकः विपत्रसङ्केतः, एकः पत्रसङ्केतः च भविष्यन्ति, यत्र ग्राहकाः स्वकीयाः परिदेवनाः पञ्जीकर्तुं शक्ष्यन्ति। अद्यतने एतस्मिन् कार्यक्रमे केन्द्रीयः वित्तमन्त्री, भारतीय रिजर्व बैंकस्य अध्यक्षः अपि उपस्थितौ भविष्यतः। विदेशमन्त्रालयस्य प्रवक्ता अरिन्दमः बागची उक्तवान् यत् चीनेन पूर्वम् अपि सीमाक्षेत्रेषु निर्माणकार्याणि कृतानि, यत्र दशकेभ्यः अवैधरूपेण अधिकृतानि क्षेत्राणि अपि समाविशन्ति। तेन उक्तं यत् भारतेन अस्माकं क्षेत्रेषु चीनस्य एतादृशाः अवैधाः अधिकाराः, अनुचिताः घोषणाः न कदापि स्वीकृताः सन्ति। प्रशासनेन सर्वदा राजनयिकमाध्यमेन एतादृशानां कार्यकलापानां स्पष्टः विरोधः कृतः, भविष्ये च करिष्यति एव। प्रशासनेन सेतुमार्गादीनां निर्माणं समेत्य सीमावर्ती क्षेत्रेषु आधारभूतसंरचनां दृढीकर्तुम् अनेके पदक्षेपाः कृताः। एतेन पदक्रमेण सीमावर्तिषु क्षेत्रेषु स्थानीयजनेभ्यः आवश्यकसुविधाः प्रदत्ताः। अपि च भारतीय शासनेन भविष्ये अपि एतादृक् कार्याणि सम्पादयिष्यन्ते।
विदेशमन्त्रालयेन इदमपि उक्तं यत् प्रशासनं देशस्य सम्प्रभुतायाः अखण्डतायाः च रक्षायै प्रतिबद्धम् अस्ति। Reports had also appeared in the media earlier this year on this issue. As we had stated then, China has undertaken construction activities in the past several years along the border areas, including in the areas that it has illegally occupied over decades. India has neither accepted such illegal occupation of our territory, nor has it accepted the unjustified Chinese claims. Government has always conveyed its strong protest to such activities through diplomatic means and will continue to do so in the future. विदेश मंत्रालयस्य प्रवक्त्रा अरिंदम बागची इत्येतेन उक्तं यत् भारत-पाकिस्तानयोः मध्ये भूमियात्रा पक्षद्वयस्य समन्वयेन वाघा एकीकृतस्य निरीक्षणस्थलस्य माध्यमेन सीमितमापदण्डे प्रवर्तिता आसीत्। गुरुपर्व अभिलक्ष्य एषः निर्णयः कृतः यत् 1500 तीर्थयात्रिणाम् एकः समूहः नवेम्बर् मासस्य 17 दिनाङ्कतः 26 दिनाङ्कं यावत् पाकिस्तानस्य यात्रां करिष्यति। We all are aware that movement through the Kartarpur corridor was suspended in March 2020 due to COVID-19 pandemic. Land travel between India and Pakistan is since being conducted on a limited scale through the Atari Wagah integrated checkpost in coordination with the Pakistani side, and both sides follow their own extant rules and health guidelines. In view of the significance of Guru Purab and the sentiments associated with it, it has been decided that a jatha of around 1,500 pilgrims will visit Pakistan from November 17 to 26 this year via the Atari Wagah ICP. This visit is covered under the 1974 bilateral protocol between India and Pakistan on visits to religious shrines. The pilgrims are scheduled to visit Gurudwara Shri Darbar Sahib, Gurudwara Shri Panja Sahib, Gurudwara Shri Dehra Sahib, Gurudwara Shri Nankana Sahib, Gurudwara Shri Kartarpur Sahib, and Gurudwara Shri Sacha Sauda. देशे राष्ट्रव्यापिनः कोविड-19 रोधि सूच्यौषध प्रदानाभियानस्य अन्तर्गतं साम्प्रतं यावत् 1,10,74,000 च सूच्यौषधमात्राः जनेभ्यः प्रदत्ताः। यः सायङ्कालं यावत् 6,70,848 अपि अधिकाः सूच्यौषधमात्राः जनेभ्यः प्रदत्ताः। अस्मिन् महत्त्वपूर्णकार्ये स्वयोगदानार्थं चिकित्सकानां, परिचारिकाणाम्, अन्येषां स्वास्थ्यकर्मिणां च सहयोगः प्रशंसनीयः अस्ति। भारतीय ऋतुविभागेन सूचितं यत् तमिलनाडौ वायोः अल्पापीडस्य क्षेत्रं 12 किलोमीटर् मितेन प्रतिहोरात्मकवेगेन चेन्नई नगरस्य समीपे स्थितम् उत्तरीयतटं प्राप्तम्। एतद् अनुमीयते यत् अद्य सायङ्कालं यावत् एतत् वायोः आपीडः पश्चिमोत्तरदिशि गत्वा क्षीणः भविष्यति। तमिलनाडु, पुद्दुचेरी, दक्षिणीयान्ध्रप्रदेशेषु मत्स्यपालकाः समुद्रं न प्रवेष्टुं भारतीय ऋतुविभागेन परामृष्टाः सन्ति। ध्यानास्पदं तथ्यमिदं यत् तमिलनाडुराज्ये विगत कतिपयदिवसेभ्यः अतिवृष्टिः प्रवर्तते। जम्मूकश्मीरे सुरक्षाबलैः एका महत्त्वपूर्णा उपलब्धिः प्राप्ता। श्रीनगरस्य बेमिनायां जाते संघर्षे सुरक्षाबलैः एकः आतङ्कवादी मारितः। आरक्षिदलेन सूचितं यत् श्रीनगरस्य बेमिना क्षेत्रे आतङ्कवादिनाम् अवैधप्रवेशम् अभिलक्ष्य गुरुवासरे रात्रौ सुरक्षाबलानि तत्र नियोजितानि आसन्। अत्रावधौ आतङ्कवादिनः गोलिकाप्रहारं कृत्वा पलायितुं प्रयतितवन्तः, परम् अस्मिन् क्रमे भटैः एकः आतङ्कवादी मारितः। ध्यातव्यमस्ति यत् पूर्वमेव कुलगाम जनपदे अपि सुरक्षाबलैः एकः आतङ्कवादी मारितः आसीत्। ऑस्ट्रेलिया 20x20 क्षेपचक्रीयायाः ICC विश्वचषकीय क्रिकेट स्पर्धा श्रृङ्खलायाः निर्णायकचक्रं प्राविशत्। गुरुवासरे आयोजिते प्रतियोगितायाः द्वितीये उपान्त्यचक्रीये द्वन्द्वे ऑस्ट्रेलिया देशेन पाकिस्तानं 5 क्रीडकैः पराजितम्। प्रथमं दण्डेन क्रीडिता पाकिस्तानेन ऑस्ट्रेलिया दलस्य समक्षं 77 धावनाङ्कानां विजयलक्ष्यं स्थापितम्। प्रत्युत्तरे ऑस्ट्रेलिया दलेन 5 क्रीडकानां हानिपूर्वकम् एतत् लक्ष्यं प्राप्तम्। अद्य लोकसेवा प्रसारण दिवसः अस्ति।
ध्यानास्पदमस्ति यत् महात्मा गान्धी एकवारम् एव 47-अधिक-1900तमे वर्षे नवेम्बर् मासस्य 12 दिनाङ्के दिल्ल्याः आकाशवाणीम् आगतः। तदा आरभ्य प्रतिवर्षम् एतत् दिनं लोकसेवाप्रसारणदिवसरूपेण आमान्यते। महात्मा गान्धी विभाजनस्य अनन्तरं हरियाणायाः कुरुक्षेत्रे अस्थायीरूपेण विद्यमानान् विस्थापितान् 47-अधिक-1900तमे वर्षे नवेम्बर् मासस्य 12 दिनाङ्के एव आकाशवाणी माध्यमेन सम्बोधितवान् आसीत्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। हर दिन बदलती दुनिया,